विष्णुवल्लभः मृत्युव्याधि भयं तस्य नास्ति किञ्चित् खलु युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि द्वौ मासौ बन्धनान् मुक्तिर् विप्रवक्त्रत् श्रुतं यदि मृतवत्सा जीववत्सा षण्मासं श्रवणं यदि नौकायां संकटे युद्धे पतनात् जयमाप्नुयात् लिखित्वा स्थापयेत् गेहे नाग्निचोर भयं क्वचित् राजस्थाने जैनीत्यां प्रसन्नाः सर्वदेवता ॐ ह्रीं ब्रह्माणि ब्रह्मलोके च वैकुण्ठे सर्वमङ्गला इन्द्राणी अमरावत्यम्बिका वरुणालये यमालये कालरूपा कुबेरभवने शुभा महानन्दाग्निकोणे च वायव्यं मृगवाहिनी नैऋत्यां रक्तदन्ता च वैशान्यां शूलधारिणी पतले वैष्णवी रूपा सिंहले देवमोहिनी सुरसा च मणिदीपे लङ्कायां भद्रकालिका रामेश्वरी सेतुबन्धे विमला पुरुषोत्तमे गिरिजा औड्रदेशे च कामाख्या नीलपर्वते कालिका वङ्गदेशे च